संतोष प्रवीणा लक्ष्मी नाम दे हनीसाय नाम कुमारस्य सह कुटुंबस्य जनार्दन नाम असो यस्ताम्रो असव्यो वसत्पतिनीलग्रीवो विलोहितः नमः प्रेमुं च धन्वनस्त्वमुभयोरात्नियोज्यां याश्च ते हस्तैषवः पराता भगवो वपा अवतत्यधनुस्वगुणसहस्राक्षसते सुधे विशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनुःकपर्दिनो विसल्यो बाणवागो उत अनेसन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमय नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो इषुमध्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वपतिभ्यश्च वो नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो कृत्सेभ्यः कृत्सपतिभ्यश्च वो नमो